शुभासुनाशकं नमामि तं विनायकम् चेतनातिकरं नमोदितात्मभास्वरं नमस्वरारि नमः सुरारिनिज्झरं नताधिका पुरुद्धरम् सुरेश्वरं निधेश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रयेत् परात्परं निरन्तरं समस्तलोकशङ्करभास्वरम् अकिञ्चनातिमार्जनं चिरन्तनोत्तराजनं पुरारिपूर्वनन्दनं सुरारिगर्वशर्वणम् कञ्चनासभीषणं धनञ्जयादिभूषणं कपोलदानवारणं वने पुराणवारणम् कान्तिकान्तिकान्तकान्तमन्त्रिकान्तिकात्मजम् अचिन्तघातके हृदस्मरन् गणेश्वरम् आरोग्यतामदोषतां सुसाहितीं सुपुत्रतां समायुतां युरश्च भूतिमभ्युपैते जोषिरात् निशुम्भशुम्भमर्दिनीं प्रचण्डमुण्डखण्डनीं वने रणे प्रकाशिनीं भजामि विन्दवासिनीम् त्रिशूलरत्नधारिणीं धराभिघातहारिणीं गृहे गृहे निवासनीं भजामि विन्दवासिनीम् दरिद्रदुःखहारिणीं सदां विभूतिकारिणीं वियोगशोकहारिणीं भजामि विन्दवासिनीम् लसत्सुलोलिलोचनां लता सदा वरप्रदां कपालशूलकारिणीं भजामि विन्दवासिनीम् गते मुदा गदाधरां शिवां शिवप्रदायिनीं वरावराननां शुभां भजामि विन्दवासिनीम् त्रिसेन्द्रजामिनिप्रदां त्रिसाध्यरूपधारिणीं जले स्थले निवासिनीं भजामि विन्दवासिनीम् विशिष्टसृष्टिकारिणीं विशालरूपधारिणीं महोदरां विशालिनीं भजामि विन्दवासिनीम् पुरादिरादिसेवितां मुरारिभक्तखण्डनीं विशुद्धबुद्धिकारिणीं भजामि विन्दवासिनीम् विशुद्धबुद्धिकारिणीं भजामि विन्दवासिनीम् विशुद्धबुद्धिकारिणीं भजामि विन्दवासिनीम् विशुद्धबुद्धिकारिणीं भजामि विन्दवासिनीम् कर्पूरगौरं करुणावतारं सदावतारं वीरधारं सदावतारं विद्यावन्दे भवानी चैतन्यनाम्नि त्वमेव माता जगता त्वमेव त्वमेव बन्धुः त्वमेव विद्याधनं त्वमेव त्वमेव सर्वं त्वमेव देव हरे राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे हरे कृष्ण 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 हरे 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 राम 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 हरे हरे कृष्ण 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 हरे हरे राम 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 हरे हरे कृष्ण हरे जलेन पुष्पैरेवाभिवन्दनं श्रीरारोग्यार्थे स्मात्माभिवन्दनं श्रीगणेशाम्बिकाभ्यां नमः कर्पूरमङ्गलनीराजनं समर्पयामि मङ्गलनीराजनं दिदीपं दर्शयामि। जय बोल गणेश महाराज की।